मायाश्लिष्टो विष्णुः स्थिरचरुगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताव्यनयनः। गदी शङ्ख्री चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योवति निजसुखांसेन मधुहा। लये सर्वं सन्मन्हरति कलयायस्तु स विभुः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। असूनायम्यादौ यमनियममुख्यैः सुकरणैः निरुध्येयं चित्तं हृदि विमयमानीय सकलं। यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलम्। नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। महेन्द्रादिर्देवो जयति दितिज्ञानस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते। बलारातेर्गर्वं परिहरति असौ विजयिनः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। विनायस्य ध्यानं व्रजति पशुतां सूकरमुखां विनायस्य ज्ञानं जननमृतिभयं याति जनता। विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। नरताङ्कोटङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामो वामो व्रजशिशुवयस्यो अर्जुनसखः। स्वयंभूर्भूतानां जननउचितचारा सुखदः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुद्रुदजः। सतां दाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। श्रियाश्लिष्टो विष्णुः स्थिरचरुगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताव्यनयनः। गदी शङ्ख्री चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योवति निजसुखांसेन मधुहा। लये सर्वं सन्मन्हरति कलयायस्तु स विभुः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। असूनायम्यादौ यमनियममुख्यैः सुकरणैः निरुध्येयं चित्तं हृदि विमयमानीय सकलम्। यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलम्। नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। महेन्द्रादिर्देवो जयति दितिध्यानस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते। बलारातेर्गर्वं परिहरति यसौ विजयिनः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। विनायस्य ध्यानं व्रजति पशुतां सूकरमुखां विनायस्य ज्ञानं जननमृतिभयं याति जनता। विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। नरताङ्कोटङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामो वामो व्रजशिशुवयस्यो अर्जुनसखः। स्वयंभूर्भूतानां जननउचितचारा सुखदः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुद्रुदजः। सतां दाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। श्रियाश्लिष्टो विष्णुः स्थिरचरुगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताभ्यनयनः। गदी शङ्क्री चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योवति निजसुखांसेन मधुहा। लये सर्वं सन्मन्हरति कलयायस्तु स विभुः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। असूनायम्यादौ यमनियममुख्यैः सुकरणैः निरुध्येयं चित्तं हृदि विमयमानीय सकलम्। यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलम्। नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। महेन्द्रादिर्देवो जयति दितिज्ञानस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते। बलारातेर्गर्वं परिहरति यसौ विजयिनः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। विनायस्य ध्यानं व्रजति पशुतां सूकरमुखां विनायस्य ज्ञानं जननमृतिभयं याति जनता। विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। नरताङ्कोटङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामो वामो व्रजशिशुवयस्यो अर्जुनसखः। स्वयंभूर्भूतानां जननउचितचारा सुखदः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुहृदजः। सतां दाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। श्रियाश्लिष्टो विष्णुः स्थिरचरुगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताव्यनयनः। गदी शङ्क्री चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योवति निजसुखांसेन मधुहा। लये सर्वं सन्मन्हरति कलयायस्तु स विभुः शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। असूनायम्यादौ यमनियममुख्यैः सुकरणैः निरुध्येयं चित्तं हृदि विमयमानीय सकलम्। यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेषु मम भवतु कृष्णोक्षिविषयः। पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा। यमित्यादौ वेदो वदति जगतामीशममलम्। नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। महेन्द्रादिर्देवो जयति दितिध्यानस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते। बलारातेर्गर्वं परिहरति असौ विजयिनः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। विनायस्य ध्यानं व्रजति पशुतां सूकरमुखां विनायस्य ज्ञानं जननमृतिभयं याति जनता। विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। नरताङ्कोटङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामो वामो व्रजशिशुवयस्यो अर्जुनसखः। स्वयंभूर्भूतानां जनन उचितचारा सुखदः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुद्रुदजः। सतां दाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। श्रियाश्लिष्टो विष्णुः स्थिरचरुगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताव्यनयनः। गदी शङ्क्री चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योऽवति निजसुखांसेन मधुहा। लये सर्वं सन्मन्हरति कलयायस्तु स विभुः शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। असूनायम्यादौ यमनियममुख्यैः सुकरणी निरुध्येयं चित्तं हृदि विमयमानीय सकलं। यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलम्। नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेषु मम भवतु कृष्णोऽक्षिविषयः। महेन्द्रादिर्देवो जयति दितिध्यानस्य बलतो। न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते। बलारातेर्गर्वं परिहरति असौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। विनायस्य ध्यानं व्रजति पशुतां सूकरमुखां। विनायस्य ज्ञानं जननमृतिभयं याति जनता। विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। नरताङ्कोटङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामो वामो व्रजशिशुवयस्यो अर्जुनसखः। स्वयंभूर्भूतानां जनन उचितचारा सुखदः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुहृदजः। सतां दाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः।